ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। क्षेत्रज्ञ विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्रागुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मा विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मदं मम तच्चेत्रै यच्च यादृच्च यद्विकारि यतस यत् ससयो यत्प्रभावश्च तच्च मासेन मे शृणु ऋषिभिर्बहुधा गीतं सन्धोभिर्विविधैः स्मृतक् ब्रह्मसूत्रपदै चैव येदुमद्भिर्विनिश्चितैः महाभूतान्य अहङ्कारक बुद्धिरव्यक्तमेव च इन्द्रियाणि तसैकञ्च पञ्चचेन्द्रिय गोचराः इच्छाद्वेषसुखं दुःखं संघातश्चेतना कृतिः एतच्चेत्रं समासेन सविकारमुदाकृतम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषान् दर्शनम् असक्तिरनभिष्वङ्गः पुत्रताराकृतादिषु नित्यं च समसिद्धत्वम् इष्टानिष्टो भवतिषु मयि सानन्ययोगेन बुद्धिरव्यभिचारिणी विविक्तदेशसेवित्वम् हरतिर्जन संसति अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञाननाथ दर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानै यततोऽन्यथा ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न दुच्यते सर्वतः पाणिपातं तत् सर्वदोषिषु रोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभास असक्तं सर्ववृच्छैव निर्गुणं गुणभोक्तिर्च बहिरन्तश्च भूतानाम् असरन्न सरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतपतिरुचतज्ञेयं किरशिष्णु ब्रह्मविष्णु च जेयो ज्योतिषमभिधक्यो ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं
कृति सर्वस्य विष्ठितम् इति क्षेत्रं तदा ज्ञानं नेयं चोक्तं समासतः मद्भक्तये तद्विज्ञाय मद्भावयो भवत्यते प्रकृतिं पुरुषं चैव विद्यानादि उपावपि विकारांश गुणांश्चैव भित्ति प्रकृति संभवान् कार्याकारणकर्तृत्वे येदु प्रकृतिच्यते पुरुषः सुखदुःखानां भोक्तृत्वे येदुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृते चान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च कर्ता भोक्ता महेश्वरः परमात्मेति साव्युक्तः देहेऽस्मिन् पुरुषः परः यायौ वेति पुरुषं प्रकृतिं च गुणैशः सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मन अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते देभी चादि तरन्त्येव मृत्युं श्रुतिपरायणाः यावत् यञ्जायते किञ्चित् सत्त्वं स्थावर संगमम् क्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यः पश्यति स पश्यति समं पश्यन्ति हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृतित्यैव च कर्माणि क्रियमाणानि सर्वशः स यः पश्यति तदात्मानम् अकर्तारं स पश्यति यथा भूतपृथक्भावम् एकस्थमनुपश्यति तदा एव च विस्तारं ब्रह्म सम्पद्यते तथा अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं कौशं यात् आकाशन्नोपलिप्यते सर्वत्र अवस्थितो देहे तत्तात्मनोपलिप्यते यदा प्रकाशयत्येकः कृष्णल्लोकमिमं रविः क्षेत्री तदा कृष्णं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम दर्शदिते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच
परं भूय प्रवक्ष्यामि नानानां नानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गदाः इदं नानमुपाश्रित्य मम साधर्म्यं कदाः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम यो निर्मगद्ब्रह्म तस्मिन् गर्भं तदाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममगद्योनिः अगबीज बीज प्रदपिता सत्वं रजस्तम इति गुणा प्रकृते संभवाः निबद्धन्ति महाबाहो देहिनगमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखल संगेन भत्नाति ज्ञान संगेन जानग न रजो रागात्मकौ विद्धि तृष्णा संग समुद्भवम् तन्निबध्नाति कौन्तेय कर्म संगेन देहिनं तमस्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजकर्मणि भारत ज्ञानमावृत्य तु तमक प्रमादे संजयत्युत रजस्तमसाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते नानै यदा तदा विद्यात् विवृतं सत्त्वमित्युत लोभ प्रवृत्तिरारम्भक कर्म नाम समस्पृहा रजस्येतानि जायन्ते विवृते भरदर्षभ अप्राकाशो प्रवृत्तिश्च परमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयै याति देहपृथु तदोत्तम विदालोकान् अमलान् प्रतिपद्यते रजसे प्रलयं गत्वा कर्म संगिषु जायते तदा प्रलीनस्तमसि मूढायोनिषु जायते कर्मणः सुकृतस्यासुख सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं नानन्तमसः फलं सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ताः अथो गच्छन्ति तामसाः नान्यं गुणभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणाभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुनोवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अदितो भवति प्रभो किमाचार
कथं चैतान् त्रीन् गुणानधिवर्तते। श्री भगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न त्वेषे सम्प्रवृत्तानि नाविरतानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विसार्यते गुणा वर्तन्त इत्येव यो वतिष्ठति लिङ्गते समदुःखसुखस्वस्थः समलोष्टास्म मगाञ्चनक तुल्य प्रिया प्रियोति धीरक तुल्य नित्यात्म संस्तुतिः मानापमानयो तुल्यक तुल्यो मित्रावे पक्षयोगो सर्वारंभ परित्यागी गुणातीतः स उच्यते माञ्च योग्य विचारेण भक्ति योगेन सेवते सा गुणान् समतीतेतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाकम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम योगः। श्री भगवानुवाच ऊर्ध्वमूलमदं मदशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तो वेद स वेदवित् अदसोत्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनु सन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येक ततो बलप्यते नान्तो न जाति न स सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् कदान्ननि वर्तन्ते भूयः तमेव साध्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोघ जितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः निद्वन्द्वैर्मुक्ताः सुखदुःख संज्ञैः कच्छन्यमूढा पदमौययन्तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यत्कत्वा न निवर्तन्ते तत्धाम परमं ममिवांसो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षते शरीरस् यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रजनं घ्राणमेव च
अधिष्ठाय मनचायं विषयानुपसेवते उत्क्रामन्दं स्थितितौ वापि पुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्य कृतात्मानः नैनं पश्यन्त्यसेतसः यादित्यकदन्ते जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो वित्ति मामहं कामाविश्य च भूतानि तारयाम्यगमोचसा उष्णामेषौषधी सर्वाग सोमो भूत्वा रसात्मकः अगौ वैश्वानरो भूत्वा प्राणिनान्तेह माश्रितः प्राणापानसमायुक्तः वसाम्यन्नं चतुर्विधं सर्वस्य साकं कृति सन्निविष्टाक सर्वस्य साकं कृति सन्निविष्टक मत्तस्मृतेर्ज्ञानमभोजनं च वेदैः स सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविदेव शाखं द्वाविमौ पुरुषौ लोके क्षरशाक्षर एव च क्षरक्षर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तम पुरुषत्वन्यक परमात्मेत्युदाकृतक यो लोकत्रयमावेश्य विभत्यव्यय ईश्वरः यस्मात् क्षरमधितोऽहम् अक्षरादपि सोत्तमः अधोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवम सम्मूढाः जानाति पुरुषोत्तमं सा सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुत्तमं मया नख एतद्भूत्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम दशदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः ओम श्री परमात्मने नमः अथ षोडशोऽध्यायः दैवासुर संवत् विभाग योगः श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगौ व्यवस्थितः तानन्तमश्च यज्ञश्च स्वाध्यायस्तव आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं तया भूते स्वलोलुप्त्वं मातवं शरीरचापलं तेजक्षमा धृतिः शौचम् अक्रोधो नातिमानिता भवन्ति संवदन्ते अभिजातस्य भारत तम्भो दर्भोऽपि मानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरे दैवी संवत् विमोक्षाय निवन्ताय यासुरी मता मा शुषस् संवदन् दैवीम् अभिजातोऽसि पाण्डव पित्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरस प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुराः न शौचन्नापि चाचारः न सत्यन्ते सुविद्यते
असत्यमप्रतिष्ठन्ते जगताकुरणीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मा तोल्पभूत्यः प्रभवन्ययुक्र कर्माणक क्षयाय च जगधोचिताः काश्रित्य दुष्पूरं दम्भामान्न मदान्विताः मोहात् गृहीत्वा सत्प्रकान् प्रवर्तन्ते सुसिव्रताः सित्तामपरिमेयञ्च प्रलययान्तमुभाश्रिताः कामो भोग परमाग एतावतिति निश्चिताग आशाभाष शतैर्भक्ताग काम क्रोधपरायणाग ईगन्ते कामभोगान्तम् अन्यायेनार्थ संजयान् इदमध्यमया लब्ध्वम् इवं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यस्यति पुनर्धनम् असौ मया गतः शुक्रुः अनिष्येच्छापरानपि ईश्वरोगमगं भोगी सिद्धोगं फलवान् सुखी आढ्योऽपि जनवानस्मि पुण्योऽस्ति शत्रुसो मया यक्ष्ये मोदिष्ये ज्ञानविमोहिताः अनेकसिद्धविभ्रान्ताः मोहजालसमवृताः प्रसक्ता कामभोगेषु वदन्ति नरकेषु सौ आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भो नाविधिपूर्वकम् अहंकारं फलधर्मं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषतोऽप्य सूयकाः तानकन्त्विषदः क्रूरान् संसारेषु नराधमान् इक्ष्वां यशस्रमशुभान् आसुरीस्वेव योनिस् आसुरी योनिमापन्नाः मूढा जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यतमां गतिं त्रिविधं नरकस्यो एतं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरक आचरत्यात्मनः श्रेयः ततो याति परागतिं यः शास्त्रविधिमुद्धृत्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुगन्न परागतिं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ नात्वा शास्त्रविधानोक्तं कर्म कर्तृविगार्कसे ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभागयोगः। अर्जुनोवाच ये शास्त्रविधिमुद्धृज्य
सृज्य यजन्ते श्रद्धयान्विताः तेजान्निष्ठातुका कृष्ण सत्त्वमागोरजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी सेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धश्च एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणां सान्ये यजन्ते तामसा जनाः विहिदं घोरं तव्यन्ते ये धभोजनाः दम्भा अहङ्कारसंयुक्ताः कामरागफलान्विताः कर्षयन्तः शरीरस्थं भूतग्रामसेतसः माञ्चैवान्तः शरीरस्थं तान् विद्या सुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा तानं तेषां भेदमिमं शृणु आयुस्सत्त्वफलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरास्थित्याग आहारस् सात्विकप्रियाः कट्वं ललवानात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःख शोकमयप्रदाः यादायामं कदरशं भूतिपर्युषितं च यत् उच्छिष्टमपि कामेत्यं भोजनं तामसप्रियम् अबलाकाङ्क्षिभिर्यज्ञः विधितृष्टो य इच्यते यष्टौ यमे वेदि मनः समाधाय स सात्विकः अभिसन्धायतु फलं कम्भार्थमपि सैव यत् युज्यते भरतश्रेष्ठ तय्यज्ञौ भित्तिराजसं विधिहीन नं सृष्टान्नं मंत्र विधिहीन न सृष्टान्नं मंत्रहीनमदक्षिणं श्रद्धा विरहितयज्ञं तामसं परिषक्षते देवद्विजगुरु प्राज्ञाभूषणं शौचमार्जवम् ब्रह्मचर्यमहिंसा च सारिणं तप उच्यते अनुद्वेगरौ वाक्यं सत्यं प्रगीतं च यत् स्वाध्यायाप्य सनं चैव वाङ्मयं तप उच्यते यद प्रसादसौ चैयत्वं मौनमात्मविनिग्रहः संशुद्धिन् ये दत्त तपो मानसमुच्यते श्रद्धया परया दत्तं तपस्तत्रिविधं नरके अबलाकाङ्क्षिभिर्युक्तैः सात्विकं परिषक्षते सत्कारमान् भूचार्थं तम्बोधम्भेन सैव यत् क्रियते तदिह प्रोक्तं राजसं सलमध्रुवं मूढग्राहेणात्मनो यत् वीरया क्रियते तपः परस्योत्सादनार्थौ वा तत्तामसमुदाकृतं तादव्यमिति यत्तानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तत्तानं सात्विकं स्मृतं यत् प्रत्युपकारार्थं
फलमुत्तिस्य वा पुनः दीयते च परिक्लिष्टं तत्तानं राजसंस्मृतम् अते चकाले यत्तानम् अभाद्रेभ्यश्च दीयते असत्कृतमवज्ञातं ज्ञातं तत्तामसमुदाकृतं ओं तत्सदिति निर्देशक ब्रह्मणस्तिरिविद स्मृतक ब्राह्मणास्तेन वेदाश्च यज्ञा च विहिता पुरा तस्माद्धूमित्युदाकृत्य यज्ञतानत भाग्याः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसत्याय फलैयज्ञधवक्रियाः तान क्रिया च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा चप्तौपातयुज्यते यज्ञे तपसि ताने च स्थितिति सदिति सोच्यते कर्म सैव तदर्थीयम् सदित्येव भीदीयते अश्रद्धया कुदन्तत्वं तत्तं तपस्तप्तं कृतञ्जयत् असदे उच्यते पार्थ न स तत्प्रेत्यनो यिक ओं दर्शदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः। मोक्ष संन्यास योगः। अर्जुनोवाच संन्यासस्य महाभागो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक्केशि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागौ विचक्षणाः त्याज्यन्तोऽसवतीत्येके कर्म प्राहुर्मनीषुणः यज्ञदानतपःकर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरत सत्तमा त्यागो ये पुरुषौ यात्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपःकर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनाति मनुष्याणां एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमं नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहादस्य परित्यागः तामसः परिकीर्तितः दुःख मेत्येव यत्कर्म कायक्लेश भयात् त्यजेत् सा कृत्वा रजसन्त्यागं नैव त्यागफलल्लभेत् कार्यमेत्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागे सत्त्वसमाविष्टः मेधावी छिन्न संशयः
न हि देह पृथा शाक्यं त्यक्तुं कर्माण्य शेषतः यस्तु कर्मफलत्यागी सा सत्यागी सत्यागीत्यभिधीयते अनुष्टमिष्टं मिश्रं च त्रिविधं कर्मणा फलं भवत्यत्यागिनां प्रेत्य नदि सन्यासी नाङ्वसित् पञ्चैतानि महाभागो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणञ्च पृथग्विधं विविक्तान् च पृथक् श्रेष्ठाः दैवं चैवात्र पञ्चमं शरीरवाङ्गमनोभिर्यत् कर्म प्रारभते नरक न्यायौ वा विपरीतौ वा पञ्चैते तस्य हेतवः तत्रैवं सदित्कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नागं कृतो भावः बुद्धिर्यस्य न लिप्यते अत्वापि सा इमान् लोकान् न गन्ति न निबध्यते जनानन्नेयं परिज्ञाता त्रिविधापकर्म सोत्थना करणं कर्म कर्तेरि त्रिविध कर्म संकरक ज्ञानं कर्म च कर्ता च त्रिदैव गुण भेदतः प्रोच्यते गुणसंख्याने यथावच्छृणु तान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नाना भावान् पृथक्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानविद्धि राजसं यत् कृत्स्नवदे कस्मिन् कार्ये सक्तमकैतुकम् अतत्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं संकरहितम् अरागत्वेषदकृतम् अफलप्रेप्सुण कर्म यत्तत्सात्विकमुच्यते यत् कामेप्सुण कर्म सागङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाकृतम् अनुबन्धं क्षयं सिम्लाम् अनपेक्षय च पौरुषं मोघधारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्घो न औवाति तृतीयोत्साहस मन्वितः सिद्धयोर्निर्विकारक कर्ता सात्विक उच्यते रागे कर्म फल प्रेक्षुग लुप्तो हिंसात्मकोशुषिः हर्षा शोकान्विक कर्ता राजस परिकीर्तितः अयुक्त प्राकृतस्तप्तः षठो नैष्कृति कोलसक विषाधीकशूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेस्तैव गुणतस्त्रिविधं शृणु प्रोच्यं मानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेति बुद्धिश्च पार्थ सात्विके यया धर्ममधर्मं च कार्यं च कार्यमेव च
अयथावत् प्रजानाति भुक्तिः सा भारतराजसे अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतां स भुक्तिः सा भारततामसे तृतीयव्यया धारयते मनप्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या तिरितिः सा भारत सात्विके यया तु धर्म कामार्थान् धृत्या धारय तेषु न प्रसंगेन फलाकांक्षी तिरतिस्सा पार्थ राजसे यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृतिश्चा पार्थ तामसे सुगन्ध्विता नीन्द्रिविधं शृणु मे भरतर्षभ अभ्यासात्म सात्रमदे यत्र दुःखान्तञ्च निगच्छति यत्सदग्रे विषमिव परिणामे श्रुतोपमं मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मा बुद्धिप्रसादजं विजयेन्द्रियसंयोगात् यत्तत्प्रेममृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदक्रेजानुबन्धे च सुखं मोगणमात्मनः नेत्रालस्य प्रमादोत्थं तत्तामसमुदाकृतं न तस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्त्वं प्रकृति चैर्मुक्तं यथेभिः स्याद्रिग्भिर्गुणैः ब्राह्मणा क्षत्रिया विषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमो तमस्तपःशौचं क्षान्तिराजवमेव च ज्ञानविज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजोत्रितीर्थाख्यं दाक्ष्यं युद्धेशाप्यपलायनं तानिमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिकौ रक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिसर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे कर्मण्यप्रतः संसिद्धिर्लभते नरक स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यद प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स विश्वकर्मणा तमफ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् वधर्मे विगुणः परधर्मास् मनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सकजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भहि दोषेण धूमेनाग्निर्वावृताः असक्तबुद्धिः सर्वत्र सिद्धात्मा विगतस्पृहक नैष्कर्म्य सिद्धिं परमं संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तदाप्नोति निबोध मे समसेनै कौन्तेय निष्ठा जानस्य या
दानस्य या परा भूतया विसिद्धया युक्तः धृत्यात्मानन्यं यच सप्ताधीन् विषयां त्यक्त्वा रागद्वेषौ युधस्य च विविक्त सेवी लग्वासी यदवाक्कायमानसः ध्यान योग परो नित्यं वैराग्यं समुपाश्रितः अहंकारं फलधर्मं कामं क्रोधं परिग्रहं विमुच्य निर्मम शान्तः ब्रह्म भूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोषति न काङ्क्षते समसर्वेषु भूतेषु मद्भक्तिं लभते परां भक्तिया मामभिजानाति यावान् यस्यास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशदे तदनन्तरं सर्वकर्माण्यपि सदा पूर्वाणो मत्यभाश्रयः मत्प्रसादात् वाप्नोति शाश्वतं पदमव्ययं सेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदा दर्घाणि मत्प्रसादात् तरिष्यसि अथ सेत्वम अहंकारात् न श्रोष्यसि विनक्ष्यसि यद अहंकारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैषव्य वसायस्ते प्रकृतिस्त्वान् नियोक्ष्यति स्वभावेशेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् कर्ष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृदेषु शेषु न तिष्ठति भ्रामयन् सर्वभूतानि यत्र रूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं सदानं प्राप्स्यामि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यतरं मया विमृशैतदशेषेण यदेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजीमान् नमस्कुरु मामे वैस्यसि सत्यन्ते प्रतिजाते जाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अकण्त्वा सर्वभावेभ्यः मोक्षयिष्यामि मा शुशक इदं ते नादपस्थाय न भक्ताय कदाचन न सा शुश्रूषवे वाच्यं न च मायोऽभ्यसूयति या इमं परमं गुह्यं मद्भक्ते त्वभिदास्यते भक्तिं मयि परां कृत्वा मामे वैस्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अध्येष्व तेषय इमं धर्म्यं संवादमावयोः नानयज्ञेन तेनागं इमिष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयात
शृणुयादपि ये यो नरः शोभे मुक्त सुखाल्लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोघः स्मृतिर्लब्धा इत्वत्प्रसादान् मयाच्युत स्थितितोऽस्मि कदा सन्देहः करिष्ये वसनं तव। सञ्जय उवाच इत्यहौ वासुदेवस्य पार्थस्य च महात्मनः संवादमिममस्रौषम् अद्भुतं रोम अर्षणं व्यासप्रसादात् श्रुत्वान् एतत् गुह्यमहं परं योगं योगैयोगेश्वरात् कृष्णात् साक्षात् कथय स्वयं। राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महाराजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। कृष्णार्पणम्। सकलमु कृष्णार्पणम्।